रात्रियाति पुनः प्रकाश किरण ही सूर्य सरत्यंबरे स्नान प्रत्यवसान मेलन विधिर निद्रा ततो जायते ईर्ष्या द्वेष भयं मिथः परिजने नित्यं परिदृश्यते शर्वर्यां कृत कार्य शांत मनसा कंचित क्षणं चिंतया सदा संस्कृतत्वं हि संरक्ष्य स्नान प्रत्यवसान कर्मलीनाः सुहृदः दर्शकाः एषा अहम् अभिनन्दनं करोमि सर्वेषां ऋचा ससुप्रभातं शर्वरीं यावत् संततं हि शांतमनसा कार्यसंपादकाः प्रियाः दर्शकाः एषः नारायणदत्तः अहम् नौमि सकलान् संस्कृतप्रियान् दर्शकाः शांतमनसा ननु वयं यदा तिष्ठामः तदा अधिकं अनुभवामः कथनस्य तात्पर्यम् अथ सुभाषितस्य स्वारस्यमपि अतः विना विलम्बम् अद्य अपि सुभाषितस्वारस्यम् आप्तुं सरामः स्वीयं सुभाषित प्रभागं प्रति कामं कामयमानस्य यदा काम समृद्ध्यति अधैनमपरः कामस्तृष्णा विद्यति बाणवत् कामना करने वाले मनुष्य की एक कामना जब पूर्ण होती है तो दूसरी कामना उपस्थित हो जाती है। वस्तुतः तृष्णा बाण के समान तीक्ष्ण प्रहार करती है। अतः व्यक्ति को अधिक कामना या इच्छा नहीं करनी चाहिए। When one wish of a person who wishes is fulfilled, another wish appears. In fact, craving strikes as sharp as an arrow. So one should not wish or desire more. सम्यक् सुभाषितात् पश्चात् साम्प्रतं वयं वर्धामहे अग्रिम प्रभागं प्रति अथ दर्शकाः च जानन्ति अस्माकं यत् अग्रिमः प्रभागः अस्ति सप्रवाहं प्रवाहिवार्ता प्रस्तुतेः तर्हि वार्तावलीम् अनवर्थिकाः प्रवाहिवार्ताः पश्यामः सक्रमम् प्रधानमंत्री नरेन्द्र मोदी प्रगते द्विचत्वारिंशत्तमस्य संस्करणस्य उपवेशनस्य अध्यक्षतां कृत्वा द्वादश प्रमुखाः परियोजनाः समीक्षितवान् अवधेयास्पदमस्ति यत् प्रगतेः सक्रिय शासनाय यथासमयं कार्यान्वयनाय च सूचना संचार प्राविधिक्याधृतः बहुविधः दर्शमञ्चः अस्ति यत्र केन्द्रप्रशासनेन सह राज्यशासनानामपि सहभागिता भवति प्रधानमंत्री नरेन्द्र मोदी अंतरराष्ट्रीय सहकारिता दिवसस्य अवसरे नवदिल्ल्यां सप्तदशं भारतीयं सहकारी सम्मेलनं संबोधितवान् विभिन्नेषु मतेषु चर्चा उपयुज्यमानानां सर्वोत्तम पद्धतीनां प्रदर्शनं समक्षमागतेषु पन्थाह्वानेषु विमर्शः अथ च भारतस्य सहकार्यान्दोलन विकासाय भविष्ये नीतिगत दिग्निर्धारणम् अत्र प्रामुख्यम् अभजन्त दिल्ली विश्वविद्यालयस्य शताब्दी समारोहस्य समापन कार्यक्रमं संबोधितवान् प्रधानमंत्री नरेन्द्र मोदी प्रधानमन्त्रिणा उक्तं गतशताब्दीतः प्रतिभां बौद्धिकं विकासं च सन्ततं संवर्धयितुं अग्रेसरः अस्ति दिल्ली विश्वविद्यालयः इति समान नागरिक संहिताम् आश्रित्य विनिर्मितया कार्मिक लोक प्रतिदेवना विधिन्याय सम्बद्धया संसदीय समित्या जुलाई मासस्य तृतीय दिनांके विद्यायोगः विचारोपस्थापनाय आहूतः इतः पूर्वम् आयोगेन समान नागरिक संहिताम् उद्दिश्य विभिन्न हितधारकाणां विचाराः आमन्त्रिताः जम्मू कश्मीरस्य बालतल पहलगाम मार्गयोः वार्षिकी अमरनाथ यात्रा प्रारब्धा बम बम भोले हर हर महादेव इत्याद्युद्घोषैः समग्रं वातावरणं तत्रत्यं प्रतिध्वनितम् अभवत् एतस्मिन् समये श्रद्धालवः अतीव उत्साहिताः दृष्टाः द्विषष्टिदिनानि यावत् जायमानाम् एतां यात्रां सफलां विधातुं प्रशासनपक्षतः यात्रिणां सुरक्षायै विशेष प्रबन्धाः प्रकल्पिताः सन्ति संयुक्तराज्यामेरिकायाः शीर्षन्यायालयेन एकस्मिन् ऐतिहासिके निर्णये तत्रत्य विश्वविद्यालयेषु वर्णादिभेदाधारेण प्रवेशप्रक्रियायां रोधः प्रवर्तितः राष्ट्रपतिः जो बैडेन् इत्येषः निर्णयम् एतं सम्यक् न इति उक्तवान् तावत् डोनाल्ड ट्रम्प् इत्येषः शीर्षन्यायालयस्य निर्णयं समर्थितवान् भारतस्य प्रथितयशाः ओलिम्पिक विजेता नीरजः चोपडाः नूतनं कीर्तिमानं रचितवान् सः लुसाने डायमंड लीग इति पुरुषाणां कुन्तकक्षेप प्रतियोगितायाम् उत्कृष्टप्रदर्शनपुरस्सरं स्वर्णपदकं विजितवान्
भारतेन एशिया महाद्वीपीय कबड्डी चैंपियनशिप इत्येतस्यां प्रतियोगितायां विजयश्रीः समर्जिता। प्रतियोगितायाः अन्त्यचक्रे भारतेन रोमाञ्चयुते द्वन्द्वे द्विचत्वारिंशत् द्वात्रिंशत् इत्यङ्कान्तरालेन ईरानदलं पराजित्य सफलता अधिगता। ध्येयास्पदमस्ति यत् अष्टमवारं भारतेन एषा प्रतिष्ठिता प्रतियोगिता विजिता अस्ति। जगतः वार्ता वैविध्येन संक्षेपतः ननु प्रवाहि वार्ताभिः सुपरिचायिताः, यत्र प्रवर्धमानं भारतीयं यशः अपि समये समये वयं प्रसृतं पश्यामः। प्रसृतं भारतीयं यशः तु इतोऽपि प्रसारयति अस्माकं प्रधानमन्त्री। आम्, अत एव अद्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः साम्प्रतिक देशद्वय यात्राम् आश्रित्य सर्वत्र तदीय यशो विस्तारकं वृत्तविशेषं पश्यामः। श्रुति परंपरा इतिहासः च प्रमाणयति यदा यदा कश्चन मनस्वी तपस्वी यशस्वी वा भारत प्रतिनिधिस्सन् विदेशं गतः तदा तदा सः महाजनः भारतस्य संस्कृतेः सुगन्धिं तत्र तत्र प्रसार्य प्रत्यागतः। एतस्मिन् एव क्रमे युगपुरुषत्वेन राराज्यते वैश्विकपटले सर्वथा ज्ञातः प्रतिष्ठितः च नेता अस्मत् प्रधानमंत्री नरेन्द्रः मोदी। अनतिचिरमेव संयुक्तराज्य अमेरिकीयां मिस्रदेशीयां च राजकीय यात्रां सफलतापूर्वकं सम्पाद्य स्वदेशं प्रत्यागतः। नास्ति संशयः यत् स्वप्रयत्नेन दूरदर्शितया च विश्वं योगमयं कृतवान् प्रधानमंत्री। प्रधानमंत्री नरेन्द्र मोदी तदीय राजकीय यात्रान्तर्गतं संयुक्तराज्य अमेरिकां यदा प्राप्तः तदा लोकाः मार्गे तत्रत्य संसदि च अभिनन्दने मोदी मोदी इति जयघोषान् कुर्वन्तः दृष्टाः। राष्ट्रपतिः जो बाइडेन इत्येषः जिल बाइडेन इत्येषा अपि सुहृन् मनसा तदीयं स्वागतं कृतवन्तौ। अत्रावसरे प्रधानमंत्री मोदी संयुक्तराज्य अमेरिकीय संसदि अपि संबोधितवान्। तत्र सदनं संबोध्य मोदी तावत् प्रथमः प्रधानमंत्री अभवत् येन संयुक्तराज्य अमेरिकीय संसद द्विवारं संबोधिता। तत्र मोदिनः संबोधनानन्तरं सदस्याः उत्थाय कर्तलध्वनिना भारत प्रधानमन्त्रिणम् अभिनन्दितवन्तः। भारत समुदायं सम्मिल्य व्हाइट हाउस इत्यत्र सः राजकीय भोजरूपं सम्माननम् अपि सम्प्राप्तवान्। संयुक्तराज्य अमेरिकायाः सफलयात्रानन्तरं मिस्रदेशस्य प्रथमराजकीय यात्रां कृतवान् प्रधानमन्त्री नरेन्द्र मोदी। तत्रत्य शीर्षनेतृत्वं सम्मिल्य मिस्र वास्तव्यान् भारतीय समुदायं च मिलितवान्। मिस्र राजधान्यां कायरो इत्यत्र सः मिस्र राष्ट्रपतिम् अब्देल फतेह अल सीसी इत्येतं सम्मिल्य विविधवार्तामपि कृतवान्। प्रधानमंत्री नरेन्द्र मोदी भारतीय संस्कृतिं परम्पराः भारतवीरान् च कथम् अपि न विस्मरति, अतः सः सर्वत्र प्रसिद्धिम् आदरं च प्राप्नोति। तत्र मोदी हेलियोपोलिस राष्ट्रमंडल युद्ध स्मारके हुतात्मभ्यः भारतवीरेभ्यः श्रद्धांजलिं समर्पितवान्। सहैव विविधस्थलेषु प्रवासम् अपि कृतवान्। तत्रैव मिस्रदेशस्य सर्वोच्च राजकीय सम्माननेन अपि सम्मानितः अभवत् प्रधानमंत्री नरेन्द्र मोदी। वस्तुतः अस्ति प्रधानमंत्रिणः नरेन्द्र मोदिनः कौशलम् एतत्, यत्र कुत्रापि गच्छति स्वीयेन व्यवहारेण तत्रत्यान् जनान् आत्मीयान् करोति एव। एतादृशस्य व्यवहारकुशलस्य नरेन्द्र मोदिनः यदि जायते जयः तर्हि मोदी मोदी इति जयघोषः तु अस्ति कश्चन सामान्यप्रसङ्गः। वार्तावलीवृत्तं डीडी न्यूज़। अहो, अखिलमपि विश्वं मोदीमयं जातम्। सत्यमेव, प्रधानमन्त्रिणः वैदेशिकी या काचिदपि यात्रा राष्ट्राय सुमंगला सर्वप्रकारेण आढ्यङ्करी सिद्ध्यति एव। सत्यमभिहितं ऋचे। दर्शकाः, अस्मदीयः त्रिज्या प्रभागः अपि ज्ञानविज्ञानक्षेत्रीयैः विद्वद्भिः सदा आढ्यङ्करः भवति एव।
तावत् अद्य कः स्यात् त्रिज्या प्रभागीयः अतिथिविशेषः अस्माकः। अद्य वाटावल्याः त्रिज्या प्रभागान्तर्गतम् अस्मदीयम् आतिथ्यं भजमाना अस्ति दिल्ली विश्वविद्यालयस्य संस्कृतविभागीय आचार्या प्रोफेसर मीरा द्विवेदीवर्या। राजस्थानस्य वनस्थली विद्यापीठस्य प्रबुद्धा छात्रा छात्रप्रिया अध्यापिका यस्याः पाठनकौशलं ज्ञानपूर्णाभिभाषणं च संस्कृतजगति सुप्रसिद्धमस्ति यस्याः कुशलमार्गनिर्देशने अनेके छात्राः अनुसंधानकार्याणि संपाद्य विद्यावारिध्युपाधिं प्राप्तवन्तः आधुनिकमहिला संस्कृतनाटककार प्रभृतीनाम् अनेकेषां पुस्तकानां रचयित्री वर्तमाने च दिल्लीविश्वविद्यालयस्य संस्कृतविभागे प्राध्यापिकात्वेन छात्राणां ज्ञानसंवर्धने संलग्ना साहित्यशास्त्रमर्मज्ञा डॉ. मीरा द्विवेदी महाभागा अद्य वार्तावल्याम् अतिथित्वेन अस्माभिः सह साक्षात्कारार्थम् उपस्थिता अस्ति। नमस्कारः महोदये, वार्तावली कार्यक्रमे भवत्याः हार्दिकं स्वागतं करोमि। नमो नमः। महोदय, भवत्याः अध्ययनाध्यापनक्षेत्रं संस्कृतमस्ति, तावत् ज्ञातुम् इच्छामि यत् संस्कृताध्ययनं प्रति भवती कदा रुचिमती सञ्जाता? मदीया प्रारम्भिकी शिक्षा उत्तर प्रदेशस्थे लीलावतारस्य बालमुकुन्दस्य श्रीकृष्णस्य जन्मभूमौ लीलाभूमौ वृन्दावने अभवत्। तत्र श्रीमद्भिः स्वामी शरणानन्द महात्मभिः स्थापिते मानवसेवासङ्घ नामके आश्रमे बालिका बाल मन्दिरे बालिकानां निवासस्य व्यवस्था आसीत्। तत्रैव मम बाल्यकालः यातः। अतः शान्ते आश्रम वातावरणे आध्यात्मिक वातावरणे मम रुचि संस्कृते अध्यात्म विषयेषु समुत्पन्ना। महोदये, वनस्थली विद्यापीठतः दिल्ली विश्वविद्यालयं यावत् अध्यापन शिक्षणानुभवः भवत्याः अस्ति, तर्हि ज्ञातुम् इच्छामि यत् द्वयोः संस्थानयोः अपि अध्यापनक्रमे भवती कीदृक् समाह्वानम् अनुभवति? उभयोः विश्वविद्यालयोः मध्ये भूयान् भेदः अस्ति। वनस्थली विद्यापीठं महिलानां कृते आवासीय विश्वविद्यालयः वर्तते, समग्रतया आवासीय विश्वविद्यालयः अस्ति। तत्र शिक्षकाः अध्यापकाः छात्राश्च सर्वे विद्यापीठ परिसरे एव निवसन्ति, अतः तेषां मध्ये आत्मीयः सम्बन्धः परिवारवत् भवति। परं दिल्ली विश्वविद्यालयः महासागर इव वर्तते, अतः यदा कदा शिक्षाणां दायित्वं यद् किञ्चित् अस्ति तत् कक्षा अध्यापनेन सहैव पूर्यते। अर्थात् शिक्षक छात्रयोः मध्ये आत्मीय सम्बन्धस्य अल्पता अस्ति। अस्य कारणम् अस्ति यत् विश्वविद्यालये दिल्ली विश्वविद्यालये छात्राणां संख्या अपि भूयसी वर्तते, तद् अनुपाते शिक्षकाणां संख्या स्वल्पतरा अस्ति। महोदये, भवती साहित्य शास्त्रे पारंगता अस्ति, एतत्तु सकलमपि संस्कृत जगत् जानाति एव, साहित्य शास्त्रस्य अध्ययनाय कथम् इतोपि रुचिः वर्धितुं शक्यते? आम्, साहित्यं स्वभावतः सरसम् अस्ति, सरस विषयः अस्ति, रुचिकरविषयः अस्ति। परन्तु अध्यापनदृष्ट्या कक्षायां प्रायः सैद्धान्तिकपक्षस्य अध्यापनम् एव मूलतः प्रचलति इति न्यूनता वर्तते अस्माकं शिक्षाव्यवस्थायाः इति मदीया मान्यता वर्तते। अतः छात्राणां अधिकाधिकं कक्षायां सक्रियता वर्धेत इति उपायः, तदर्थं प्रयासः करणीयः। उदाहरणार्थं यदा नाटकस्य अध्यापनं कक्षायां प्रचलति तदा लोकजीवनस्य काचित् दैनन्दिनी या घटना भवति तया घटनया योजयित्वा अध्यापनीयम्।
एवमेव संवादानां योजना कथं क्रियते, कथं तस्य लेखनस्य अभ्यासः कर्तुं शक्यते, अतः मौलिक प्रतिभायाः विकासस्य अवसरः अपि कक्षायाम् एव दातव्यः। पाठनकाले पद्यानां पाठनकाले विशेषतः यत्ति गति रूपेण श्लोकानां पाठ अपि कक्षा कक्षे छात्राणां रुचिवर्धनाय पर्याप्तं भविष्यति इति अहं मन्ये। एवं च यदा कदा न तु सर्वदा छात्राणां स्थिति अध्यापक भूमिकायाम् अपि करणीया, अथवा कक्षा कक्षे अध्यापनस्य अवसरः दातव्यः, तर्हि तेषां रुचिः शनैः शनैः वर्धिष्यते, अन्यच्च संस्कृताध्यापनं रुचिपूर्णं भवेत्। एतत्तु बहु रुचिकरं भविष्यति। साहित्यं समाजस्य दर्पणः इति विदुषां मतम्। अत्र साहित्यशास्त्रस्य सामाजिकपरिदृश्ये, विशेषतः आधुनिकपरिदृश्ये किं योगदानं भवितुम् अर्हति, एतत् ज्ञातुम् इच्छामि। यथार्थम् उक्तवती भवती यत् साहित्यं समाजस्य दर्पणं, तत्र सामाजिकजीवनं प्रतिबिम्बितं भवति। साहित्यसर्जना स्वोद्देश्यप्रक्रिया अपि वर्तते। साहित्यशास्त्रकारैः साहित्यरचनायाः उद्देश्यानि प्रतिपादितानि, अतः केवलं मनोरञ्जनं साहित्यस्य उद्देश्यं नैव भवति। वयं पश्यामः यत् रामायण महाभारतादीनां रचना सहस्राब्दी प्राक् अभवत्, परम् अद्यापि तेषां जनजीवने प्रभावः वर्तते, जनमानसे स्थायी रूपेण प्रभावः तेषां दृश्यते। अतः जनाः कथयन्ति रामादिवद् वर्तितव्यं न रावणादिवद् इति, अतः आचरणस्य परिष्करणम् अपि रचनाकारस्य दायित्वं भवति, न केवलं मनोरञ्जनं। यतोहि यद्यद् आज गीता यथा कथयति यद्यद् आचरति श्रेष्ठस्तत् तथैवेतरो जनः, अतः रचनानां नायकः जीवने जनजीवने प्रभावं पातयति, अतः तत् सर्वं मनसि कृत्वा एव रचनाकारः रचनाकर्मणि प्रवृत्तः भवति। आमां सत्यं। भवती आधुनिक महिला संस्कृत नाटककार इत्याख्यं पुस्तकं रचितवती, तदर्थं भवत्या पुरस्कारः अपि अर्जितः। तर्हि ज्ञातुम् इच्छामि यत् आधुनिक संस्कृत नाटककारे महिलानां कीदृशी भूमिका अस्ति। महिलाः या महिलाः वेदकाले वेदऋचाणां कर्त्री आसीत् सा कुत्र गता, तर्हि मदीयशोधकार्ये 13 नाट्यकर्तॄणां शताधिक रचनानां सर्वेक्षणं समीक्षणं वर्तते। अस्तु। यथा रमा चौधरी 25 बृहद् नाटकानां संरचना कृतवती। एवमेव लीला राव चौधरी महाभागया 24 एकांक रूपकाणां रचना कृता, एवम् अनेक रचनाः अत्र सन्ति। यस्मिन् देशस्य महापुरुषाणां जीवनाङ्कनं वर्तते, काश्चन रचनाः काल्पनिक्यः अपि सन्ति। एवं तर्हि साम्प्रतं वक्तुं शक्यते यत् महिला नाटककाराणां संस्कृत महिला नाटककाराणां भूमिका वर्धते, वर्धमाना अस्ति। वर्धमाना वर्तते। मयापि एकं काश्मीर क्रन्दनम् इति नामकं रचना मया प्रणीता। अत्र काश्मीरस्य याः समस्याः मया दृष्टा, सौभाग्यतः मह्यं बहुधा काश्मीर यात्रायाः अवसरः लब्धः। तत्र तु मम पतिदेवः भारत तिब्बत सीमा पुलिस बले नियुक्तः आसीत्, तदा अहं बहुधा गतवती। याः समस्याः तत्र दृष्टा मया, तासां सर्वासाम् अङ्कनं 5 कृतं, तेषां सङ्ग्रहः एव काश्मीर क्रन्दने वर्तते। अस्माकं दर्शकानां कृते अथ संस्कृतं प्रति रुचिमतां छात्राणां कृते भवत्याः कः सन्देशः भविष्यति? आम्, बहु समीचीनः प्रासङ्गिकः प्रश्नः अस्ति। अध्यापनकाले मया दृष्टः यत्
छात्राणां रुचिः छात्राणां दृष्टिः परीक्षा केन्द्रिता भवति संस्कृताध्ययने तु पूर्णं समर्पणम् अपेक्षितं वर्तते सत्यं तो तर्हि यः पाठ्यक्रमः निर्धारितः स समग्रतया सेवनीय अभ्यसनीयश्च परीक्षा केन्द्रिता दृष्टि तु तात्कालिक भवति तेन न तु संस्कृतस्य नैव स्वकीयस्य कल्याणं भवितुं शक्यते अतः जानीमः अनभ्यासे विषम विद्या अतः सर्वप्रथमं तु अहम् इदं कथयितुम् इच्छामि यत् समग्रतया समर्पणेन कक्षायां स्वाध्याये च निश्चया प्रवर्तितव्यम् अन्यच्च नियमितं संस्कृतस्य वार्ताः वार्तावली कार्यक्रमः अवश्यं श्रोतव्याः दर्शनीयाश्च इति मम सन्देशः सर्वेषां छात्राणां कृते वर्तते बहु शोभनं महोदय संस्कृतं संस्कृतसाहित्यं च प्रति भवत्याः संप्रेरकान् विचारान् श्रुत्वा अस्माकं दर्शकाः संस्कृताध्ययने लग्नाः छात्राः लाभान्विताः भविष्यन्ति इति मे विश्वासः वार्तावली कार्यक्रमाय भवत्या समयः प्रदत्तः वार्तावली पक्षतः तदर्थम् अहं भवत्यै भूरिशः धन्यवादान् प्रकटयामि नमस्कारः भवत्या कृते अपि अहं धन्यवादान् वितरामि बहु सम्यक् साहित्य सांसारिकेभ्यः नूनं प्रतीयेत साक्षात्कारः एषः हृदयाह्लादकरः मन्ये मीरा साहित्ययोः सम्बन्धः तु पूर्वतः अद्यावधि अपि सर्वैः कर्णगोचरी क्रियते आम् तदानीन्तनकाले अपि मीरा स्वीय रसाप्लावितैः गीतैः रसाधीश्वरं कृष्णमेव स्मरति स्म आम् भवती अपि अधुना काव्यरसे मग्ना इव प्रतिभाति मीरामेव स्मरति उत वा गीतमपि कः खलु संस्कृतगीतानां शृङ्खलां शक्नोति विस्मर्तुं न कश्चन अपि दर्शकाः प्रत्यग्रम् अस्माकं स्पर्धागीतं वयं पुनः सव्याजं स्मारयामः एतदस्ति गीतम् एतस्य गीतस्य गेयतानुकूल मौलिकानुवादः अस्मभ्यं दिनद्वयाभ्यन्तरे प्रेषणीयः अथ स्पर्धा परिणामः च अग्रिमाङ्के घोषयिष्यते तर्हि शीघ्रमेव गीतानुवादस्य स्वीया प्रतिलिपिः प्रेषणीया अस्ति सर्वैः संस्कृतप्रियैः यतः अल्पकालः एव अस्ति अवशिष्टः एतदङ्कस्य अल्पकालिकः समयः अपि अस्मान् निर्दिशति यत् विरामः स्वीकरणीयः अस्माभिः इति अस्तु दर्शकाः आगामि सप्ताहे पुनरागमिष्यामः पुनर्दर्शनाय अस्तु अधुना नमो भवद्भ्यः नमो वश्च सूर्यस्पर्धि किरीटमूर्ध्वतिलक प्रोद्भासि भालान्तरम् कारुण्याकुलनेत्रमार्द्रहसि तोलासं सुनासापुटम् कण्डोद्यं मकराभकुण्डलयुगं कण्डोज्ज्वल कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गद कङ्कणोत्तम महारत्नाङ्गुलीयाङ्गित चतुष्क संगत गदा शंकारी पंके रुहां कांची कांचन कांची लांची तलस पीतांबरालंबिनी आलंबे विमलांबुज द्युति पदां मूर्तिं तवार्तिच्छिदं त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्द्यादपि सौन्दर्योत्तरतोऽपि
सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो